श्री सीतारामचंद्राभ्याम नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं सप्तत्रिंशः सर्गः। तप्यमाने तदा देवे सेन्द्राः साग्निपुरोगमाः सेनापतिमभीप्सन्तः पितामहमुपागमन्। ततो ब्रुवन् सुराः सर्वे भगवन्तं पितामहम्। प्रणिपत्य सुरा राम सेन्द्राः साग्निपुरोगमाः। येन सेनापतिर्देव दत्तो भगवता पुरा स तपः परमास्थाय तप्यते स्म सहोमया। यदत्रानन्तरं कार्यं लोकानां हितकाम्यया संविधत्स्व विधानज्ञ त्वं हि नः परमागतिः। देवतानां वचः श्रुत्वा सर्वलोकपितामहः सान्त्वयन् मधुरैर्वाक्यैः त्रिदशानिदमब्रवीत्। शैलपुत्र्या यदुक्तं तत् न प्रजाः स्वासु पत्नीषु तस्या वचनमक्लिष्टं सत्यमेव न संशयः। इयमाकाशगङ्गा च यस्यां पुत्रं हुताशनः जनयिष्यति देवानां सेनापतिमरिन्दमम्। ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तं सुतम्। उमायास्तद्वहुमतं भविष्यति न संशयः। तच्छ्रुत्वा वचनं तस्य कृतार्था रघुनन्दन। प्रणिपत्य सुराः सर्वे पितामहं पूजयन्। ते गत्वा परमं राम कैलासं धातुमण्डितम्। अग्निं नियोजयामासुः पुत्रार्थं सर्वदेवताः। देवकार्यमिदं देव समाधत्स्व हुताशन। शैलपुत्र्यां महातेजो गङ्गायां तेज उत्सृज। देवतानां प्रतिज्ञाय गङ्गामभ्येत्य पावकः। गर्भं धारय वै देवी देवतानामिदं प्रियम्। इत्येतद्वचनं श्रुत्वा दिव्यं रूपमधारयत्। स तस्या महिमां दृष्ट्वा समन्तादवशीर्यत। समन्ततस्तदा देवीम् अभ्यषिञ्चत पावकः। सर्वश्रोतांसि पूर्णानि गङ्गाया रघुनन्दन। तमुवाच ततो गङ्गा सर्वदेव पुरोगमम्। अशक्ताधारणे देव तेजस्तव समुद्धतम्। दह्यमानाग्निना तेन सम्प्रव्यथितचेतना। अथाब्रवीदिदं गङ्गां सर्वदेव हुताशनः। इह हैमावते पार्श्वे गर्भोऽयं सन्निवेश्यताम्। श्रुत्वा त्वग्निवचो गङ्गा तं गर्भमतिभास्वरम्। उत्ससर्ज महातेजाः श्रोतोभ्यो हि तदा नघ। यदस्या निर्गतं तस्मात् तप्तजाम्बूनदप्रभम्। काञ्चनं धरणीं प्राप्तं हिरण्यमतुलप्रभम्।
ताम्रं कार्ष्णायसं चैव तैक्ष्ण्यादेवाभिजायत मलं तस्याभवत्तत्र त्रपुसी सकमेव च तदेतद्धरणीं प्राप्य नानाधातुर्वर्धत निक्षिप्तमात्रे गर्भे तु तेजोभिरभिरञ्जितम् सर्वं पर्वतसन्नद्धं सौवर्णमभवद्वनं जातरूपम् इति ख्यातं तदा प्रभृतिराघव सुवर्णं पुरुषव्याघ्र हुताशनसमप्रभं तृणवृक्षलतागुल्मं सर्वं भवति काञ्चनं तं कुमारं ततो जातं सेन्द्राः सह मरुद्गणाः क्षीरसंभावनार्थाय कृत्तिकाः समयोजयन् ताः क्षीरं जातमात्रस्य कृत्वा समयमुत्तमं ददुः पुत्रोऽयमस्माकं सर्वासामिति निश्चिताः ततस्तु देवताः सर्वाः कार्तिकेय इति ब्रुवन् पुत्रस्त्रैलोक्यविख्यातो भविष्यति न संशयः तेषां तद्वचनं श्रुत्वा स्कन्नं गर्भपरिस्रवे स्नापयन् परया लक्ष्म्या दीप्यमानं यथानलम् स्कन्द इत्यब्रुवन् देवाः स्कन्नं गर्भपरिस्रवे कार्तिकेयं महाबाहुं काकुत्स्थज्वलनोपमम् प्रादुर्भूतं ततः क्षीरं कृत्तिकानामनुत्तमम् षण्णां षडाननो भूत्वा जग्राहस्तनजं पयः गृहीत्वा क्षीरमेकाहन सुकुमारवपुस्तदा अजयस्वेन वीर्येण दैत्यसैन्यगणान् विभुः सुरसेना गणपतिम् अभ्यषिञ्चन् महाद्युतिम् ततस्तम् अमराः सर्वे समेत्याग्निपुरोगमाः एष ते रामगङ्गाया विस्तरोऽभिहितो मया कुमारसम्भवश्चैव धन्यः पुण्यस्तथैव च भक्तश्च यः कार्तिकेये काकुत्स्थ भुवि मानवः आयुष्मान् पुत्रपौत्रैश्च स्कन्दसालोक्यतां व्रजेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 37 सर्गः।